ज्ञानात्मकत्वमेव नीलादेर्विषयलक्षणम् इति सिद्धं। किं नाम विषयत्वं? विषयलक्षणं नाम विषयत्वं। किं नाम विषयत्वम् इति पृष्ठे ज्ञानात्मकत्वमेव नीलादेः विषयलक्षणं। योगाचारस्य अभिप्रायः ज्ञानात्मकत्वं नाम ज्ञानतादात्म्यं। ज्ञानापेक्षया अतिरिक्तः विषयः नास्ति। ज्ञानतादात्म्यमेव विषयलक्षणं नीलादेः इति तेषां पक्षः। अन्यापि युक्तिः उच्यते सहोपलम्भ नियमः इति। सहोपलम्भ नियमोऽपि इति। सहोपलम्भ नियमोऽपि ज्ञानार्थयोः अनियमं व्याप्तं भेदं। सहोपलम्भ नियमात् अभेदः नीलतद्धियोः इति बौद्धानां वाक्यं। सहोपलम्भ नियमः वर्तते। ज्ञानस्य अर्थस्य च सः उपलम्भः नियतः वर्तते। ज्ञानं यदा उपलभ्यते अर्थेन सहैव उपलभ्यते। तत्र सहोपलम्भ नियमः अपि अनयोः अभेदसाधकः। ज्ञानार्थयोः ज्ञानं यदा उपलभ्यते अर्थेन सहैव उपलभ्यते। अर्थः यदा उपलभ्यते तदा ज्ञानेन सहैव उपलभ्यते। तथा च उच्यते सहोपलम्भ नियमात् अभेदः नीलतद्धियोः इति। तदेव वदति अनियमव्याप्तं भेदं व्यापक विरुद्धोपलब्ध्या प्रतिषेधति। सहोपलम्भ नियमः किं करोति इति चेत् यत्र यत्र भेदः वर्तते तत्र तत्र सहोपलम्भ नियमः नास्ति। घटपटयोः भेदः वर्तते। घटपटयोः सहोपलम्भ नियमो नास्ति। एवं किल? यत् तत्र भेदं प्रति सहोपलम्भ नियमाभावः व्यापकः। व्यापक विरुद्धं किं सहोपलम्भ नियमाभावाभावः। सहोपलम्भ नियमः व्यापक विरुद्धस्य सहोपलम्भ नियमस्य उपलब्ध्या व्यापक विरुद्धस्य उपलब्ध्या किं सिद्ध्यति? व्याप्य विरुद्धं सिद्ध्यति। व्याप्यं भवति भेदः, व्याप्य विरुद्धं भवति अभिन्नत्वं, भेदाभावः। तथा च सहोपलम्भ नियमाभावः व्यापकः। तद्विरुद्धस्य सहोपलम्भ नियमस्य उपलब्ध्या व्याप्यस्य अभावः सिद्ध्यति, भेदस्य अभावः सिद्ध्यति। तर्हि अभेदः सिद्ध्यति इति। तदेव वदति भिन्नानां घटपटादीनाम् अनियत सहोपलम्भत्वात्। यत्र भेदः वर्तते तत्र नियत सहोपलम्भ अभावः वर्तते। तदुपरि पृच्छति सहोपलम्भ नियमः नास्ति न च असिद्धः। वेद्योपलम्भ समये वित्तेरुपलम्भः इति वाच्यम्। वेद्यम् उपलभ्यते चेत् वित्तिः उपलभ्यते इति नास्त्येव। तर्हि सहोपलम्भ नियमः कथं भवता उच्यते? ज्ञानस्य उपलम्भकाले अर्थस्य उपलम्भः भवतु। अर्थस्य उपलम्भकाले ज्ञानम् उपलभ्यते इति। ज्ञानस्य उपलम्भकाले अर्थस्य उपलम्भः भवति इति तु स्वीक्रियताम्। परन्तु अर्थस्य उपलम्भकाले ज्ञानम् उपलभ्यते इति निर्बन्धः नास्ति। अयं घटः इति अर्थः उपलभ्यते तदानीं ज्ञानम् उपलभ्यते वा? तथा नास्ति। ज्ञानम् उपलभ्यते चेत् निर्विषयकं ज्ञानं तु लोके नास्ति इति कृत्वा विषयसहितमेव ज्ञानम् उपलभ्यते इति वक्तुं शक्यते। अर्थः उपलभ्यते इत्यत्र अर्थः उपलभ्यते चेत् अर्थः उपलभ्यते चेत् अर्थ उपलब्धि इत्युक्ते ज्ञानमेव खलु उच्यते। न उपलब्धि अर्थः उपलभ्यते। उपलब्धिः अस्ति इति कथं वक्तुं शक्यते? अयं घटः इति घटस्य उपलब्धिर्भवति तदानीं ज्ञानम् उपलभ्यते इति कथं वक्तुं शक्यते? परन्तु उपलब्धिः इत्युक्ते ज्ञानमेव खलु। अर्थ उपलब्धिः अस्ति, उपलब्धेः उपलब्धिर्नास्ति किल। अर्थस्यैव ज्ञानम् अस्ति, उपलब्धेः ज्ञानं नास्ति।
परन्तु ज्ञानम् उपलभ्यते इति मन्यता जानामि इति ज्ञानस्य उपलब्धिर्भवति इति मन्यता तदानीम् अर्थः नोपलभ्यते इति वक्तुं न शक्यते कश्चन वदति वा जानामि इति कदापि न वदति लोके वयं पश्यामः किल सर्वेपि जनाः कथं भवन्ति अहं जानामि जानामि इति वदन्ति वा न अहं घटं जानामि पटं जानामि ज्योतिषं जानामि इति किमपि वदन्ति न च असिद्धः वेद्योपलम्भ समये वित्तेः उपलम्भः इति वाच्यं तत्र वदति उत्तरकालं सहैव ज्ञानेन विषयस्मरणदर्शनात् ज्ञानं जायते चेत् अनन्तरक्षणे ज्ञातो घटः इत्येव विषयं स्मरति तर्हि ज्ञानस्यापि पूर्वक्षणे ज्ञानं जातम् इति किल अर्थः पूर्वस्मिन् क्षणे घटमात्रं यदि ज्ञातं पूर्वस्मिन् क्षणे घटमात्रं यदि ज्ञातं घटो ज्ञातः इति विषयस्मरणं तु न भवति स्मरणं प्रति अनुभवः कारणं पूर्वं घटो ज्ञातः न भवति चेत् इदानीं घटो ज्ञातः इति स्मरणं कथं भवति पूर्वं घटस्य ज्ञानस्य च यद्य अनुभवो नास्ति तर्हि घटो ज्ञातः इति इदानीं स्मरणं न भवति न च अननुभूतस्य स्मरणं भवति अनुभवः नास्ति चेत् स्मरणं भवति वा तस्माद् उत्पत्तिवेलायामेव ज्ञानस्य प्रकाशनम् अङ्गीकर्तव्यम् अतः उत्पत्तिवेलायामेव ज्ञानस्य प्रकाशनम् अङ्गीकर्तव्यम् ज्ञानं यदा उत्पद्यते तदानीं ज्ञायते च स्वयं प्रकाशत्वं ज्ञायते च घटमात्रस्य ज्ञानमिति न मन्तव्यं घटस्य यदा ज्ञानं भवति तदा ज्ञानस्यापि ज्ञानं भवति तर्हि यदा यदा अर्थस्य ज्ञानं भवति तदा ज्ञानस्यापि ज्ञानं भवति न च निराकारस्य उपलब्धिरस्ति अस्तु ज्ञानं यदा जायते तदानीं प्रकाशते तर्हि अर्थस्य यदा ज्ञानं भवति तदानीं ज्ञानस्यापि ज्ञानं भवत्येव सहोपलम्भ नियमः उभयोः अस्ति इत्युक्तम् अत्र प्रश्नः ज्ञानं यदा उपलभ्यते तदानीम् अर्थस्य उपलब्धिः अस्ति इति कोऽपि नियमः अस्ति वा अर्थस्य उपलब्धिकाले नियमेन ज्ञानस्यापि उपलब्धिरस्ति इति एतावता उक्तं ज्ञानस्य उपलब्धिर्यदा भवति तदानीम् अर्थस्य उपलब्धिर्भवति इत्यत्र किमपि नियामकमस्ति वा इति पृच्छति तत्र वदति ज्ञानस्य उपलब्धिरस्ति अर्थस्य उपलब्धिर्नास्ति इति स्थितिः नास्त्येव यतः निराकारस्य ज्ञानस्य कुत्रापि उपलब्धिरस्ति वा मया उक्तं किल मम ज्ञानं जातं परन्तु विषयः न ज्ञातः इति कोऽपि वदति वा न च निराकारस्य उपलब्धिरस्ति इति सिद्धं ज्ञानात्मकत्वं नीलादेः ज्ञानात्मकत्वं सिद्धम् अवश्यञ्च स्वप्नादि बोधे वन्ध्यासुतो याति अंगुल्यग्रे हस्तिशतयूथम् अस्तियूथ शतमित्यादौ च अत्यन्त असंभवात् बाह्यस्य ज्ञानात्मकत्वमेव आकाराणाम् अभ्युपगन्तव्यम् तथा अन्यत्राप्यस्तु तस्मान्न बाह्यमस्ति इति प्राप्ते एतावता किम् आयातम् ज्ञानस्य अर्थस्य च सहोपलब्धि नियमः वर्तते इति कृत्वा नीलतद्धियोः अभेदः एव इति उक्तम् निराकारस्य ज्ञानस्य उपलब्धिर्नास्ति इति कृत्वा ज्ञानम् उपलभ्यते चेत् अर्थोऽपि उपलभ्यते इति स्वीक्रियते अर्थः उपलभ्यते चेत् ज्ञानमपि उपलभ्यते इति मन्तव्यं ततः अनन्तरं ज्ञातो घटः इति अव्यवहितोत्तरक्षणे ज्ञानसहितस्य घटस्य स्मरणदर्शनात् तथा च ज्ञानम् अर्थश्च अभिन्नावेव ज्ञानम् अर्थश्च अभिन्नौ इति स्वीक्रियते तत्र अयं निगमयति स्वाप्नबोधः भवति वन्ध्यासुतो याति इति लोकेऽपि बोधः भवति अंगुल्यग्रे अस्तियूथशतम् अंगुलेः अग्रे अस्तियूथानां शतमस्ति इति पश्यतु स्वाप्नबोधः भवति स्वप्ने गन्धर्वनगरे वयं भवामः
इति बोधा भवति, वन्ध्यासुतः याति इति बोधा भवति, अंगुल्यग्रे अस्ति यूथशतम् इति बोधा भवति। तत्र तु बाह्यपदार्थः अत्यन्तम् असम्भवी। अस्ति यूथशतम् अंगुल्यग्रे भवति वा, तथा बाह्यपदार्थः असम्भवी। तर्हि बाह्यस्य अत्यन्त असम्भवात् ज्ञानात्मकत्वे स्वीकर्तव्यम्। बाह्यपद विषयः ज्ञानात्मकः एव, ज्ञान तादात्म्यापन्नः एव, ज्ञानापेक्षया विषयातिरिक्तः न इति स्वीकर्तव्यम्। तथैव अन्यत्रापि स्तम्भादिप्रत्ययेपि स्वीकर्तव्यम्। तस्मात् न बाह्यमस्ति इति प्राप्ते, अतः बाह्यपदार्थः नास्ति इति चेत् अत्रापि अभिधीयते। योगाचारमतस्य प्रस्तावः विस्तरेण कृतः, तन्मतं खण्डयति सिद्धान्ती पार्थसारथिमिश्रः। नीलादिवित्तेरात्मांश ग्राहित्वं केन गृह्यते, नात्मना नान्यसंविद्या सापि ह्यात्मावसायिनी, अज्ञानस्थिरचित्रत्व बाह्यत्वादेन नात्मनः, असतो वापि कथं विज्ञान वेद्यता इति। नीलादिवित्तेः आत्मांशग्राहित्वं केन गृह्यते, नीलादि ज्ञानम् आत्मानमेव गृह्णाति। नीलादि ज्ञानं बाह्यं नीलपदार्थं न गृह्णाति इति भवता उच्यते। नीलादि ज्ञानं बाह्यं पदार्थं न गृह्णाति, किंच स्वमेव गृह्णाति, ज्ञानं स्वमेव गृह्णाति, स्वापेक्षया अतिरिक्तः बाह्यपदार्थः नास्ति इति भवता उच्यते। इदं केन गृह्यते? ज्ञानं स्वप्रकाशम् इति केन ज्ञायते? ज्ञानं स्वापेक्षया अतिरिक्तं पदार्थं न विषयीकरोति इति केन ज्ञायते? तत्र अद्वैतिनः स्वयं प्रकाशत्वं नाम अनन्याधीन प्रकाशत्वं इति वदन्ति, स्वविषयिकत्वं न वदन्ति ते। स्वविषयिकत्वम् उच्यते चेत् अद्वैत हानिर्भवति। विषय विषयी भावस्य भेदव्याप्यत्वात् न स्वीकुर्वन्ति। बौद्धस्तु स्वविषयिकत्वं स्वीकरोति, परन्तु तत् ज्ञानं स्वभिन्न नीलादि विषयकम् इति न स्वीक्रियते। नीलादि पदार्थस्य स्वापेक्षया भिन्नत्वाभावात् अयं भेदः ज्ञातव्यः। स्वयं प्रकाशत्वं सर्वेपि वदन्ति, केन केन रूपेण स्वयं प्रकाशत्वं वदन्ति। प्राभाकरः स्वयं प्रकाशत्वं वदति। प्राभाकर अभिमतं स्वयं प्रकाशत्वं किं रूपं? प्राभाकर अभिमतं स्वयं प्रकाशत्वं तावत् स्वविषयकत्वरूपं। विशिष्टाद्वैतिभिः ज्ञानं स्वयं प्रकाशम् इत्युच्यते, तदपि स्वविषयकत्वरूपम्। अन्यत्र विषयेण सह ज्ञानस्य संयोगसम्बन्धः इति वदन्ति। ज्ञानस्य स्वेन साकं संयोगसम्बन्धः नास्ति, तत्र तादात्म्यमेव सम्बन्धः, तथापि स्वविषयकत्वं स्वीक्रियते। परन्तु बौद्ध योगाचाराः स्वविषयकत्वं स्वीकुर्वन्ति चेदपि ज्ञानं विषयविशिष्टम् इति न स्वीकुर्वन्ति। विषयस्य ज्ञानापेक्षया भिन्नत्वाभावात् तत्र पृच्छते, ज्ञानं स्वाभिन्न विषयकमेव भवति इति कथं भवान् जानाति? नात्मना नान्यसंविद्या ज्ञानं स्व अभिन्नं विषयमेव गृह्णाति इति वक्तुं न शक्यते। कुतः? ज्ञानं तावत् स्वं गृह्णाति, स्वाभिन्न ज्ञानं गृह्णाति इति कथं वक्तुं शक्यते? विषयाभेदः तत्र विषयः इति वक्तुं न शक्यते। ज्ञानं स्वं विषयीकरोति, तत्र विषयाभेदः विषयः भवति इति वक्तुं न शक्यते। नान्यसंविद्या वा इत्युक्तम्, अन्यज्ञानेन इदं ज्ञानं स्वाभिन्न नीलादि विषयकम् इति गृह्यते इत्यपि वक्तुं न शक्यते। अन्यज्ञानं स्वमेव विषयीकरोति, अन्यत् ज्ञानं अन्यज्ञानस्य यत् स्वाभिन्न विषयकत्वम् अस्ति तत् न विषयीकरोति, सर्वमपि ज्ञानं स्वविषयकं भवति। अतः स्वस्मिन् स्व अभिन्न नीलादि विषयकत्वं ज्ञानेन न गृह्यते, स्वेन ज्ञानेन न गृह्यते, स्वभिन्न ज्ञानेनापि न गृह्यते। अनन्तरम् अज्ञानं स्थिरत्वं, अज्ञानत्वं स्थिरत्वं, चित्रत्वं, बाह्यत्वं, इदं सर्वं
विज्ञानवेद्यं न भवति। अयमेव उपादानं करोति अत्र अग्रे। अनात्मनः तत्र बाह्यपदार्थः असत्पदार्थः भवतु, बाह्यपदार्थः सत्पदार्थो वा भवतु, उभयथापि बाह्यपदार्थः अनात्मा भवति। उभयथापि अनात्मा भवति बाह्यपदार्थः। अस्य बाह्यपदार्थस्य विज्ञानवेद्यत्वं नास्ति। तत्र बाह्यपदार्थः अज्ञानत्वात्, ज्ञानभिन्नत्वात्, स्थिरत्वात्, चित्रत्वात्, बाह्यत्वात् बाह्यपदार्थः विज्ञानवेद्यः न भवति। यथा तथा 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 तत्र आत्मांशग्राहित्वमपि विज्ञानवेद्यं न भवति। आत्मांशग्राहित्वं ज्ञानं स्वाभिन्न विषयविषयकम् इत्यत्र स्वाभिन्न विषयविषयकत्वम् इति यः अंशः अस्ति सः अंशः ज्ञानभिन्नः। अनन्तरं बाह्यत्वमेव नास्ति इत्येव तैः अङ्गीकृतं खलु। अज्ञानादीनां कथं बाह्यत्वम् आगतं? तत्र किं भवति, बाह्यपदार्थः नास्त्येव, अत एव बाह्यपदार्थः न गृह्यते इत्युक्तं। तत्र पश्यतु, उपपादनं करोति, पङ्क्तिं पठित्वा वदामि। विज्ञानवादीः सर्वमेव विज्ञानम् आत्मानमेव गृह्णाति न अन्यत्, आत्मनैव च गृह्यते नान्येन, तस्यापि अन्यस्य स्वात्मपर्यवसायित्वात् अन्यः पदार्थः स्वात्मपर्यवसायी वर्तते इति वदति। यथोक्तं नान्यः अनुभाव्या बुद्ध्यास्ति तस्याः न अनुभवापरः ग्राह्यग्राहक वैधुर्यात् स्वयं सैव प्रकाशते इति। तत्र विज्ञानवादी वदति नान्यः अनुभाव्या बुद्ध्या अस्ति, बुद्ध्या अनुभाव्यः अन्यः नास्ति, तस्याः न अनुभवः अपरः, तस्याः अन्यः अनुभवः नास्ति, तस्याः अन्यः अनुभवः नास्ति। पश्यतु, बुद्ध्या अनुभाव्या बाह्यपदार्थः नास्ति, बुद्धेः अन्यः अनुभवः अपि नास्ति, अन्यस्मिन् अनुभवे बुद्धिः विषयः न भवति। ग्राह्यग्राहक वैधुर्यात् बुद्धेः ग्राह्यमपि नास्ति, बुद्धेः अन्यद् ग्राहकमपि नास्ति, स्वयं सैव प्रकाशते, बुद्धिः स्वयं प्रकाशः भवति। यतः बुद्धिविषयकं ज्ञानान्तरमपि नास्ति, बुद्धेः विषयभूतः पदार्थोऽपि नास्ति। तत्र वदति तमेवं वादिनं प्रत्युच्यते, तमेवं वादिनं प्रति उच्यते, सिद्धान्तिनः उच्यते नीलादिज्ञानस्य आत्मावसायित्वं। नीलज्ञानं स्वाभिन्न पदार्थविषयकं नाम स्वविषयकमेव, आत्मावसायित्वं केन ज्ञायते? अनन्तरं नीलाद्याकारः विज्ञानस्यैव इति केन ज्ञायते? नीलस्य ज्ञानाकारत्वं, नीलाकारः ज्ञान तादात्म्यम् इति केन ज्ञायते? न तावद् आत्मनैव ज्ञायते इति वक्तुं न शक्यते। न हि नीलम् इदं नीलम् इत्यत्र इदं नीलम् इति ज्ञाने नीलपदार्थः भासते। तत्र नीलपदार्थः ज्ञानाभिन्नः इत्यपि भासते वा? नीलाकारस्य ज्ञानात्मकत्वं तत्र न प्रकाशते। इदं नीलम् इति ज्ञाने नीलमात्रं प्रकाश्यते, इदं नीलमिति ज्ञाने नीलमात्रं प्रकाश्यते, न तु नीलम् इदं स्वाभिन्नम् इत्यपि प्रकाश्यते। इदं ज्ञानं स्वाभिन्न नीलादि विषयकम् इत्यपि न भासते, तत्र नीलं भासते। तत्र संवेद्यत्वं ग्राह्यलक्षणं, संवेद्यत्वरूप ग्राह्यलक्षणं तावत् नास्ति। अत्र सहोपलम्भ नियमादि लिंगं च भवति, अनुमानं भवति। सहोपलम्भ नियमात् अभेदः नीलतद्धियोः ज्ञायते। संवेद्यत्वलक्षणं तावत् बाह्यपदार्थस्य नास्ति। उक्तं किल, संवेद्यत्वलक्षणं तावत् बाह्यपदार्थस्य नास्ति। पूर्वमुक्तं तत्र संवेद्यत्वं नाम किम् इति आरब्धं। तत्र
एतेषां मते संवेद्यत्वे वक्तुं न शक्यते इति आरब्धम्। अत्र वदामः इत्यारभ्य सौत्रान्तिकोक्तं विषयस्य ग्राह्यत्वं खण्डितं। हेतुत्वमेव तद्युक्तं ज्ञानाकारार्पणक्षमम् इति तत्र सौत्रान्तिकेन विषयत्वम् उक्तम्। इदं विषयत्वम् अत्र वदामः इत्यारभ्य खण्डितं। संवेद्यत्वलक्षण अयोगः वर्तते बाह्यपदार्थे। अनन्तरं सहोपलम्भ नियमः वर्तते। एतादृशलिङ्गेन अनुमानं भवति। किम् अनुमानं भवति? नीलादिः ज्ञानस्यैव आकारः इति सिद्ध्यति। तेन अनुमानेन किं लभ्यते इति चेत् अनुमानेन आत्मांशग्राहित्वं ज्ञानस्य लभ्यते इति चेत् तत्र वदति इदम् अनुमानं स्वात्मांशग्राही इति कथं ज्ञायते? अनुमानान्तरेण ज्ञातव्यं। तदपि तु अनुमानम् आत्मांशग्राही चेत् इदमपि अनुमानम् आत्मांशग्राही इत्युक्तौ तर्हि आत्मांशमात्रग्राही अनुमानं ज्ञानान्तरस्य आत्मांशमात्रग्राही कथं भवति? यत् अनुमानात्मकज्ञानं ज्ञानान्तरस्य आत्मांशमात्रग्राहित्वम् इति विषयीकरोति, तत् अनुमानं स्वस्य आत्मांशग्राहित्वं कथं साधयेत्? तदर्थम् अनुमानान्तरम् अपेक्षितं स्यात्। तदपि तु अनुमानम् आत्मांशग्राही चेत् आत्मांशमात्रं विषयीकरोति चेत् ज्ञानान्तरं स्वात्ममात्रपर्यवसायी इति इदम् अनुमानं न विषयीकुर्यात्। यदि विषयीकुर्यात् अयमंशः न गृह्यते आचार्य। तत्र ज्ञानम् आत्मांशमात्रग्राही इति तेनैव ज्ञानेन न गृह्यते, अनुमानेन गृह्यते इति चेत् तत् अनुमानम् आत्मांशमात्रग्राही वा न वा? आत्मांशमात्रग्राही चेत् आत्मांशमात्रग्राहीदम् अनुमानम् अन्यस्य आत्मांशमात्रग्राहित्वं कथं विषयीकुर्यात्? स्वस्य आत्मांशग्राहित्वम् एव इति स्वीक्रियते चेत् अन्यस्य आत्मांशग्राहित्वम् इदम् अनुमिति रूपं ज्ञानं न विषयीकुर्यात्। यदि इदम् अनुमानम् आत्मांशग्राही न भवति अनवस्था। तस्य अनुमानस्य आत्मांशग्राहित्वे अनुमानान्तरम् अपेक्षितम् एवं किल? अनुमानान्तरम् अपेक्षितं भवति। अपि च इदं ज्ञानम् अनुमानरूपं ज्ञानम् अन्यस्य ज्ञानस्य आत्मांशमात्रग्राहित्वं विषयीकरोति। अस्य अनुमानस्य आत्मांशमात्रग्राहित्वम् अनुमानान्तरेण गृह्यते इत्युक्तौ बाधो भवति। अन्यस्य ज्ञानस्य आत्मांशग्राहित्वं यत् अनुमानम् अवगाहते तत् आत्मांशमात्रग्राही इति उच्यते चेत् बाधः किल? लोके पश्यतु, कश्चन जनः वर्तते, सः अन्यस्य विषये कदापि न प्रविशति इति वदामः। सः अन्यस्य विषये कदापि न प्रविशति इति अनुमानेन साध्यते चेत्, येन अनुमानेन साध्यते तत् अनुमानम् अन्यस्य विषये न प्रविशति इति चेत्, इदम् उदाहरणं सम्यक् न भवति, तद् उदाहरणं त्यजन्तु। अत्रैव स्पष्टता वर्तते। ज्ञानम् आत्मांशमात्रग्राही इति अनुमानेन गृह्यते। तद् अनुमानम् आत्मांशमात्रग्राही वा न वा? स्वमात्रग्राही वा न वा? स्वमात्रग्राही चेत् अस्य ज्ञानस्य आत्मांशग्राहित्वं न विषयीकुर्यात्। वचनव्याघातः। स्वमात्रग्राही इति उच्यते, अन्यस्य ज्ञानस्य विषये गृह्णाति इति कथनम् अयुक्तम्। यदि न तथा तर्हि अनवस्था भवति। तदेव पश्यतु, अथ अनुमानं न स्वांशग्राही, ततः नीलादिविज्ञानैः किम् अपराधम्? अनुमानं स्वांशमात्रग्राही नास्ति। तत्र नीलादिविज्ञानस्य स्वांशग्राहित्वं यदस्ति तत् अनुमानेन गृह्यते इति चेत् नीलादिविज्ञानमपि स्वांशमात्रग्राही मास्तु। किम्?
अपराधम येन तानि इदंकारास्पदीभूत बाह्य नीलादि प्रकाशकत्वेन अवभासान्यपि स्वात्मन्येव अवरुध्यन्ते तत्र इदं नीलम् इति ज्ञानं वर्तते तद् इदंकार आस्पदीभूतं यद् बाह्यं वस्तु तत्र बाह्यं नीलादिकं प्रकाशयति इदं ज्ञानम् इदं नीलमिति ज्ञानं बाह्य पदार्थ विषयकत्वेन इदं ज्ञानं प्रसिद्धं वर्तते तथापि भवता किं क्रियते स्वात्ममात्रग्राही इदं ज्ञानम् इत्युच्यते तत् कथं संगच्छते न हि तदा एतद् वक्तुं शक्यं ज्ञायते वा अनुमानं तावत् स्वांशमात्रग्राही इत्युक्तौ अनुमानविषयीभूतं नीलादिविज्ञानं स्वांशमात्रग्राही स्वभिन्न नीलादिकं न विषयीकरोति स्वाभिन्न नीलादिकमेव विषयीकरोति किमर्थं निर्बन्धः क्रियते इति अन्योपि दोषः अनात्मनः संवेदनं ग्राह्यलक्षणं सहोपलम्भनियमो वा सम्भवति न तत्र अनात्मनः स्वात्मांशग्राहित्वं नीलादिविज्ञानस्य अनुमानेन गृह्यते इत्युच्यते स्वात्मांशग्राहित्वम् इति यदस्ति तत् आत्मा नास्ति स्वभिन्नं स्वात्मांशग्राहित्वं तावत् स्वभिन्नम् अनात्मनः संवेदनं ज्ञानम् अनात्मनः ज्ञानं ग्राह्यलक्षणं सहोपलम्भनियमो वा सम्भवति अनात्मनः संवेदनं न भवति आत्मभिन्नस्य संवेदनं तव मते न भवति आत्मभिन्नस्य आत्मांशमात्रग्राहित्वस्य संवेदनं भवतां मते न सम्भवति ग्राह्यलक्षणं न सम्भवति सहोपलम्भनियमो वा न सम्भवति तेषां सर्वेषाम् एतस्मिन्नेव भवति अनुमाने व्यभिचारात् भवदीयं यद् अनुमानं वर्तते तत् तस्मिन् अनुमाने सहोपलम्भनियमः वर्तते परन्तु अभेदो नास्ति तस्मिन् अनुमाने ग्राह्यलक्षणं नास्ति तत्र ग्राह्यलक्षणं तु नास्ति अनात्मनः संवेदनं तु न भवितुमर्हति अहं श्वः वदामि अद्य